इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचको युवराज भट्टराई। आदौ मुख्यवार्ताः। संसदः वित्तसंकल्पनासत्रम् अद्य आरब्धम्। वित्तमन्त्री निर्मला सीतारामन् उभयोः सदनयोः त्रयोविंशत्युत्तर-2023 आर्थिक सर्वेक्षणं प्रास्तौत्। आर्थिक सर्वेक्षणे वास्तविक सकलगृहोत्पादस्य वृद्धेः परिमितिः प्रतिशतं 6.5 सप्तमिताभ्यन्तरे स्थास्यति इति अनुमीयते। रिजर्व बैंकेनापि प्रवर्तमान वित्तवर्षे मुद्रास्फीतिः प्रतिशतं 0.5 आशास्यते। वित्तमन्त्री श्वः एनडीए इति राष्ट्रिय जनतान्त्रिक संयुतेः सर्वकारस्य तृतीय कार्यकालस्य प्रथमं साधारणं वित्तसंकल्पनापत्रकं सम्प्रस्तोष्यति। प्रधानमन्त्री श्री नरेन्द्र मोदी उक्तवान् यत् वित्तसंकल्पनापत्रकं विकसित भारताय सुदृढम् आधारं स्थापयिष्यति। अपि च केन्द्रीय शिक्षामन्त्री धर्मेन्द्र प्रधानः उदयिरयत् यत् नीट यूजी प्रश्नपत्रोद्घाटनस्य प्रकरणे नामनिगूहनस्य नास्ति कश्चित् प्रसङ्गः। अथ वार्ताः विस्तरेण। संसदः वित्तसंकल्पनासत्रम् अद्य आरब्धम्। वित्तमन्त्री निर्मला सीतारामन् उभयोः सदनयोः त्रयोविंशत्युत्तर-2023 आर्थिक सर्वेक्षणं प्रास्तौत्। आर्थिक सर्वेक्षणे वास्तविक सकलगृहोत्पादस्य वृद्धेः परिमितिः प्रतिशतं 6.5 सप्तमिताभ्यन्तरे स्थास्यति इति अनुमीयते। रिजर्व बैंकेनापि प्रवर्तमान वित्तवर्षे मुद्रास्फीतिः प्रतिशतं 0.5 आशास्यते। आर्थिक सर्वेक्षणे प्रोक्तमस्ति यत् उत्पादानां, व्यापाराणां, सेवानां च निर्याते वृद्धेः सम्भाव्यते। अत्र इदमपि प्रोक्तमस्ति यत् भारतस्य ऋतुविज्ञान विभागद्वारा सामान्यवृष्टेः पूर्वानुमानेन दक्षिण-पश्चिम प्रावृषः सन्तोषजनकप्रसारेण च कृषिक्षेत्रे अपि निष्पादनेषु परिष्कारः आशास्यते। अनेन ग्राम्यजनयाच्यानां च परिपूर्तये साहाय्यम् अवाप्स्यते। सर्वेक्षणस्य अनुसारेण वस्तुसेवाकरस्य, ऋणशोधनस्य च वैधानिक प्रावधानेषु आधारिक परिष्काराः अपि परिपक्वाः अजायन्त, येन तेषां वाञ्छित परिणामाः प्राप्यमाणाः सन्ति। अपरत्र च महार्घता विषये रिजर्व बैंकेन आगामिनी वित्तवर्षे मुद्रास्फीतेः मुख्यपरिमितिः प्रतिशतं 4.5 अथ च 26-उत्तर-2023 वित्तवर्षे प्रतिशतं 0.1 भविष्यति इति आशास्यते। अन्ताराष्ट्रिय मुद्राकोषेण भारताय अस्मिन् वर्षे मुद्रास्फीतिः प्रतिशतं 0.6 अथ च आगामिनी वित्तवर्षे प्रतिशतं 0.2 अनुमितमस्ति। 24-उत्तर-2023 सकलगृहोत्पादानां वास्तविकी परिमितिः 20-उत्तर-2023 तुलनायां प्रतिशतं 20 अधिकम् अवर्तत। अस्मिन् वर्षेऽपि वृद्धिपरिमितिः सुदृढा भविष्यति इति सम्भाव्यते। सर्वेक्षणानुसारेण जीविकाहीनतायाः, बहुपक्षीय निर्धनतायाः च क्षेत्रेषु नैयून्यं, श्रमबलसहभागितासु च समेधनं जातमस्ति, येन विकासस्य स्थितिः समावेशिता पूर्णा अवर्तत। सर्वेक्षणे प्रोक्तमस्ति यत् सकलगृहोत्पादपरिमितौ अस्मिन् वर्षे प्रतिशतं 0.2 वृद्धिः जातास्ति। अथ च एतद्धि निरन्तरं प्रतिशतं 7 अधिकं समेधनं जातमस्ति। प्रधानमन्त्री श्री नरेन्द्र मोदी प्रोक्तवान् यत् श्वः प्रस्तोष्यमाणं वित्तसंकल्पनापत्रकम् अमृतकालस्य महत्वपूर्णम् आयव्ययविवरणं भविष्यति। संसदः वित्तसंकल्पनासत्रात् पूर्वं संसदः बहिस्ताद् वार्ताहरैः समं सम्भाषमाणः श्रीमोदी प्रोदयिरयत् यत् लोकसभा निर्वाचनेषु देशस्य जनतया निर्णयः प्रदत्तः अस्ति यत् सर्वैः राजनैतिकदलैः सम्भूय आगामी 5 वर्षपर्यन्तं देशस्य कृते कार्यम् आचरणीयम्।
मोदिना प्रोक्तं यत् अहं देशवासिभ्यः प्रत्याभूतिं ददामि यद् वयं पूर्वविहितानां प्रतिश्रुतीनां धरातले क्रियान्वयनस्य लक्ष्यं निध्याय अग्रे वर्धामहे। एतद् वित्तसंकल्पनापत्रकं 5 वर्षेभ्यः सर्वकारस्य कार्याणां दशां दिशां च विनिश्चेष्यति। अथ च एषा संकल्पना विकसितभारतस्य स्वप्नस्य सम्पूर्तये आधारभूता वर्तते। अस्मिन् अवसरे श्रीमोदिना कथितरूपेण नकारात्मक राजनीति विधानपराणां विपक्षिदलानां कट्वालोचनां कुर्वता प्रोदितं यत् तैः निजविफलताः निगूढयितुं संसदः समयोऽपि विनष्टीकृतः। विगते सत्रे संसत्सत्रस्य प्रवादनम् उल्लेखयन् श्रीमोदी उक्तवान् यत् विपक्षिदलैः सदने शासनारूढपक्षस्य स्वरस्य निपीडनस्य यत्नो विहितः। अमुना प्रोक्तं यत् लोकतन्त्रे एतादृश आचरणस्य नास्ति किमपि स्थानम्। प्रधानमन्त्रिणा सर्वाण्यपि राजनीतिकदलानि प्रोक्तानि यत् तानि आगामि 4.5 वर्षपर्यन्तं पूर्णतोदिर्षा समर्पितभावेन राष्ट्राय कार्यं कुर्युः। संस्कृतवार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ च न्यूज ऑन एआईआर चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। सर्वकारेण अद्य प्रतिपादितं यत् विगतेषु 7 वर्षेषु अवैधरीत्या परीक्षाणां प्रश्नपत्रोद्घाटनस्य किमपि साक्ष्यं प्रमाणं वा नास्ति। अपि च तेन कथित नीट यूजी प्रश्नपत्रोद्घाटन प्रकरणे न किमपि गूढम् अस्ति। लोकसभायां प्रश्नकालावधौ पूरक प्रश्नानाम् उत्तरं प्रयच्छता शिक्षामन्त्रिणा धर्मेन्द्र प्रधानेन उक्तं यत् राष्ट्रिय परीक्षण अभिकरणस्य संघटनानन्तरं तेन 40,200 मिताः परीक्षाः समायोजिताः। एनटीए द्वारा आयोजितासु परीक्षासु 4.5 कोटितोऽपि अधिकाः छात्राः सम्मिलिताः अभूवन्। श्री प्रधानः अस्मिन् प्रकरणे विपक्षनेतारं राहुल गान्धिनं वाग्बाणान् प्रहरन् उक्तवान् यत् देशस्य परीक्षा प्रणाल्यां तेन विहिता टिप्पणी निन्दनीया वर्तते। प्रतिवर्षमिव अस्मिन् वर्षे अपि श्रावणमासस्य पावनी कांवड़यात्रा अद्य समारब्धा। ध्येयमस्ति यत् कांवड़यात्रावसरे नैके श्रद्धालवः तीर्थार्थिनश्च हरिद्वार, गोमुख, गंगोत्री प्रभृतिषु पवित्रतीर्थक्षेत्रेषु गंगातटेषु च गत्वा गंगाजलम् आहरन्ति। कांवड़यात्रां निध्याय उत्तराखण्ड प्रशासनेन उत्तरप्रदेश शासनेन च कांवड़ तीर्थयात्रिणां भूरि संख्याः निध्याय सुरक्षायाः सुदृढ प्रबन्धाः प्रकल्पिताः सन्ति। हरिद्वार जनपद प्रशासनेन अनुमीयते यत् ऐषमो वर्षे कांवड़ मेलके 5 कोटितोऽपि अधिकाः श्रद्धालवः कांवड़ यात्रिणः च तत्र प्राप्स्यन्ति। अपरत्र च झारखण्डे अपि श्रावणमासे पारे लक्षं शिवभक्ताः देवघरस्थस्य वैद्यनाथ ज्योतिर्लिङ्गस्य दर्शनपूजनार्थं सम्प्राप्स्यन्ति। अथ च दिल्ल्याम् आरक्षिबलेन कांवड़ तीर्थयात्रिणां सुरक्षादृशा यातायात परामर्शाः प्रख्यापिताः सन्ति। यतो हि नैके कांवड़ तीर्थयात्रिणः दिल्लीतः एव हरियाणां राजस्थानं च प्रति प्रयान्ति। अस्मिन् वर्षे एतेषां यात्रिणां संख्या 15 लक्षतः 20 लक्षमिता भविष्यति इति अनुमीयते। भारतीय ऋतुविज्ञान विभागेन भविष्यवाणी कृता अस्ति यत् आगामिषु 3 दिनेषु गुजरात, कोंकण, गोवा, मध्य महाराष्ट्रेषु अतिवृष्टिः भविष्यति। विभागेन प्रोक्तमस्ति यत् मध्यप्रदेशे, विदर्भे, छत्तीसगढे चापि अद्य अतिशयवृष्टिः सम्भविष्यति। एतदतिरिच्य हिमाचलप्रदेशे, उत्तराखण्डे, पूर्वीय राजस्थाने, हरियाणायां, चण्डीगढे, दिल्ल्यां, उत्तरप्रदेशे च आगामि 5 दिवसेषु भृशं वृष्टिः सम्भाव्यते इति वार्ताः।